हरि ओम। श्रूयते श्रूयते आचार्य। ओके, हरि ओम। श्री गुरुभ्यो नमः। कः श्लोकः कुत्र वर्तते? अ, किं ज्ञायते? तु व्यतिरेकालङ्कारः। व्यतिरेकालङ्कारः, यस्। यस्। किन्तु कः श्लोकः अहं न जानामि। व्यतिरेकालङ्कारः। व्यतिरेको Mhm. विशेषः उपमानोपमेयोः शैला इव उन्नताः सन्तः किन्तु प्रकृतिकोमलाः। Got it? Page number 83. 83. Yes, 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 I see. व्यतिरेको विशेषश्चेत् यत्र उपमान उपमेयोः विशेषः चेत् व्यतिरेकालङ्कारः। विशेषः नाम कोऽपि विशेषः वर्णितः भवेत्, अर्थात् वैलक्षण्यं प्रदर्शितं भवेत्। एवं यदि क्रियते तर्हि व्यतिरेकालङ्कारः भवति। हरि ओम। हरि ओम, श्रूयते? हरि ओम्। आम् आचार्य, श्रूयते। परन्तु सर्वं गच्छति गच्छति आगच्छति। ऐ एम् अतः हियर्। अतः व्यतिरेकः नाम कः? यदि विशेषः वर्णितं चेत्, विशेषः नाम कः? विशेषः नाम उपमानात् उपमेये कश्चन विशेषः वर्णनीयः, अर्थात् वैलक्षण्यं वर्णनीयम्। तद्वैलक्षण्यम् अधिकगुणद्योतकं भवेत् अथवा न्यूनगुणद्योतकं भवेत्। उपमान उपमयोर्मध्ये समानगुणस्य आवश्यकता नास्ति। यदि उपमानात् उपमेये अधिकगुणः यदि उपवर्ण्यते तर्हि विशेष व्यतिरेकालङ्कारः, अथवा उपमेये उपमानात् अधिकगुणः यदि वर्ण्यते तर्हि व्यतिरेकालङ्कारः भवति। तदेव उच्यते शैला इव उन्नताः सन्तः। शैलाः इव सन्तः उन्नताः। सन्तः नाम सज्जनाः। सज्जनाः शैलाः अत्यन्तम् उन्नताः भवन्ति इति वर्तते। पर्वताः अत्यन्तम् उन्नताः भवन्ति। तद्वदेव उन्नताः नाम सज्जनाः अपि उन्नताः शैला उन्नताः उत्कृष्टाः उन्नत height in the height. Okay. शैलाः इव उन्नताः सन्तः। किन्तु पर्वताः किं भवति? पर्वतेषु मध्ये केवलं पाषाणादिकं भवति, अतः तत्र काठिन्यं भवति। परन्तु सज्जनेषु मध्ये काठिन्यं न भवति, मृदुत्वं भवति। यदि औन्नत्यं भवति, उत्कृष्टत्वं भवति, अति उच्चत्वं यदि भवति सज्जनेषु, तर्हि ते अतीव मार्दवाः भवन्ति। तेषु मृदुत्वम् अस्माकम् अनुभूयते। परन्तु शैलाः अपि लोके उन्नताः भवन्ति। हिमालय पर्वतः बहु उन्नतः वर्तते, अथवा यः कोऽपि पर्वतः स्यात् उन्नतः भवति, परन्तु
प्रकृतिकोमलत्वं नास्ति। काठिन्यं वर्तते तत्र, यतः पर्वतः पाषाणमयः भवति, अतः काठिन्यं भवति, मृदुत्वं न भवति। परन्तु सज्जनाः अपि शैलाः एव अत्यन्तम् उन्नताः इत्यस्य they are not very taller than all the persons. Okay? उन्नताः means गुणेन उन्नताः। गुणेन उन्नताः अर्थात् उत्कृष्टाः भवन्ति। किन्तु प्रकृतिकोमलाः प्रकृत्या अर्थात् स्वभावेन पुनः कोमलाः मृदुलाः भवन्ति, शैलास्तु कठिनाः भवन्ति। एवञ्च प्रकृतिकोमलाः इति अत्र उपमानं कः? अत्र उपमानं शैलः, उपमेयः कः? सज्जनः अथवा सज्जनाः। एवञ्च उपमाने काठिन्यं वर्तते, उपमेये पुनः प्रकृतिमृदुत्वं वर्तते इति उपमानादपि उपमेये अधिकगुणः उक्तः भवति। किञ्चित् वैलक्षण्यम् उक्तं, विशेषः कथितः, अतः अत्र व्यतिरेकालङ्कारः इति उच्यते। एवञ्च उपमानभूतशैलेभ्यः उपमेयभूतसज्जनानां वैलक्षण्यं वर्णितं, प्रकृतिकोमलत्वम् इति। एवञ्च व्यतिरेकालङ्कारः। व्यतिरेको नाम कः? वैलक्षण्यं। तच्च कदाचित् उपमानापेक्षया उपमेयस्य आधिक्ये न्यूनतायाम् अनुभये वा पर्यवस्यति। अत्र उपमेयात् उपमेयः उपमेय उत्कर्षपर्यवसायी। अत्र उपमेये उत्कर्षत्वम् अत्र प्रदर्शितं वर्तते। Where a distinction is pointed out between the upamana and the upameya, the figure of speech is called vyatireka. Where a distinction is pointed, okay, where a distinction is pointed out between the upamana and upameya, here good men are lofty like mountains. The good men are lofty like mountains, but are very soft by nature. But the sajjanas are very soft by nature. Now this is the example here. After comparing the good men with the mountains in the matter of loftiness, a distinction is pointed out in the matter of natural softness of the good. Okay? Natural softness in the wise man, in the good man. So here upamanat upameye vailakshanyam pradarshitam. अतः अत्र व्यतिरेकालङ्कारः भवति. This implies that the mountains are hard and thus results in the superiority of the upameya. So here upamanadapi upameye adhikyam uktam bhavati. Sometimes it may result in the inferiority of the upameya or neither superiority nor inferiority. So there also we can say Vyatireka-alankara. Okay? So everywhere upamanat upameye adhikyameva bhavet iti nasti niyamah. Upamanat upameye sometimes they can explain superiority. In sometimes maybe it is inferiority also. So the whatever it may be, but
उपमानात् उपमेये वैलक्षण्यं भवति अतः Это мало как अत्र ESL व्यतिरेकालङ्कारः делать, пока свет не отключили. अनन्तरं सहोक्त्यलङ्कारः व्यतिरेकस्य अपरम् उदाहरणम् another example for व्यतिरेक अलङ्कार पल्लवतः कल्पतरोः एषः विशेषः चरस्यते वीर भूषयति कर्णमेकः परस्तु कर्णं तिरस्कुरुते पल्लवतः कल्पतरोः एषः विशेषः करस्यते वीर हे वीर इति संबोधनं हे वीर ये ते करस्य एषः विशेषः Камал, ते करस्य इत्यस्य हस्तस्य अयं विशेषः वर्तते कः विशेषः वर्तते हस्तस्य विशेषः कल्पतरोः पल्लवतः कल्पतरोः पल्लवात् कल्पतरोः पल्लवतः इति उक्तम् कल्पतरुः वर्तते ज्ञातं वा कल्पतरुः वर्तते कल्पतरोः पल्लवः भवति पल्लवः मीन्स् range small. a soft one soft leaves soft leaves that is called pallava so कल्पवृक्षः वर्तते तस्य पल्लवः वर्तते सः पल्लवः पल्लवं स्वीकृत्य किं कुर्वन्ति कर्णे निक्षिपन्ति अत्र निक्षिपन्ति okay it is like an ornament okay so this pallava पल्लवः किं कर्णं भूषयति अस्माकं कर्णं स्त्रियः किं कुर्वन्ति कर्णे अत्र स्थापयन्ति पल्लवम् अतः कर्णं भूषयति अयं करः हे वीरा तव करः your hand that is it denies कर्णा कर्ण इत्यस्य एकः अर्थः ear the another meaning is karna means पाण्डवाः महाभारते वर्तते कर्णः किल सः कर्णः सः कर्णः दानविषये अत्यन्तं शूरः now that we are explaining that हे राजन् भवान् पुनः कर्णं तिरस्कुरुते तव करः so you are greater than that karna okay you are greater than that here another karna means here कल्पतरुः वर्तते कल्पतरु वृक्षः किं करोति कल्पवृक्षः दानं करोति कल्पवृक्षोऽपि दानं करोति परन्तु कल्पवृक्षस्य पल्लवं स्वीकृत्य कर्णे निक्षिपन्ति परन्तु तव करः हस्तः कर्णं तिरस्कुरुते so it is greater than this pallava कल्पतरु पल्लवा अतः अत्र उच्यते कल्पतरोः पल्लवः कर्णं भूषयति राज्ञः करस्तु कर्णं राधेयं तिरस्कुरुते दानातिशयेन इति उपमानात् पल्लवात् उपमेयस्य करस्य वैलक्षण्यं वर्णितं वर्तते अतः अत्र व्यतिरेकालङ्कारः अयम् उत्कर्ष पर्यवसायी अयमपि अत्रापि उपमानात् उपमेये उत्कर्षः एव वर्णितः वर्तते अत्र सो पूर्व उदाहरणे यथा उत्कर्षः उपवर्णितः
तद्वदेव अत्रापि उत्कर्षः उपवर्णितो वर्तते। एवञ्च अत्र व्यतिरेकालङ्कारः पल्लवतः कल्पतरो एष विशेषकरस्य ते वीर भूषयति कर्णमेकः परस्तु कर्णं तिरस्कुरुते। चमत्कारः वर्तते अस्मिन् श्लोके। एक एव कर्णशब्दः स्वीकृतः, परन्तु कर्णशब्दस्य अर्थद्वयं। कर्णः नाम इयर् and also the person called Radheya. सहोक्ति अलङ्कारः। सहोक्तिः सहभावश्चेत् भासते जनरञ्जनः। यत्र कुत्रापि सहोक्तिः अर्थात् सहभावः, जनरञ्जनः अर्थात् चमत्कारकारी मनोरञ्जनः, चमत्कारकारी सहभावः साहित्यं यदि भासते प्रकाशते वर्ण्यते तत्र सहोक्तिर्नाम अलङ्कारः। कुत्र इदानीम् उच्यते सहृदय हृदयाह्लादि साहित्यवर्णनं सहोक्तिः। सहृदयानां हृदयेषु आह्लादं या जनयति सा उक्तिः सहोक्तिः तथा भवेत्। सहृदयानां हृदयेषु किं तत्र हृदयेषु आनन्दं जनयेत्। तस्य राग इदानीम् उच्यते दिगन्तमगमत्तस्य कीर्तिप्रत्यर्थिभिः सह इति उक्तम्। दिगन्तम् अगमत्तस्य कीर्तिः प्रत्यर्थिभिः सह। इदानीं राज्ञः वर्णनं क्रियते। कविरेकः आगतः आस्थानं प्रति। राजा अत्र उपविशति। राजानं दृष्ट्वा कविः एवं वर्णयति। किं वर्णयति? दिगन्तम् अगमत्तस्य कीर्तिः प्रत्यर्थिभिः सह। तस्य राज्ञः कीर्तिः अयं वदति। इदानीम् अत्र वर्तते किल, तस्य राज्ञः कीर्तिः प्रत्यर्थिभिः सह। प्रत्यर्थिनः के? शत्रवः, एनिमीस्। तैः साकं दिगन्तम् अगमत्। शत्रूणाञ्च दिगन्तगमने साहित्यं चमत्कारितया कीर्तेः वर्णितम् इति सहोक्तिलक्षणसमन्वयः। ज्ञातं वा अत्र किमुक्तम् इति? अत्र किमुच्यते? राजा उद्दिश्य वदते तव कीर्तिः दिगन्तम् अगमत्। दिशाम् अवसानपर्यन्तं तव कीर्तिः वर्तते। बहुदूरं तव कीर्तिः विस्तृता वर्तते। दिगन्तं दिगन्तगमनं केषां? पुनः प्रत्यर्थिभिः सह। तव शत्रवः दिगन्तम् अगच्छन् अर्थात् दिगन्तगमनं। they are afraid from you, so they gone away from your sight and from your rajya, okay, kingdom. दिगन्तम् अगमत् तैः सह कीर्तेः सह इति कीर्तेः प्रत्यर्थिनां शत्रूणां च अत्र सहभावः उपवर्णितः। परन्तु अयं सहभावः मनोरञ्जनः वर्तते। अतः अत्र सहोक्तिरलङ्कारः। ज्ञातं वा? केवलं सहोक्तिः वर्ण्यते चेत् सहोक्तिरलङ्कारः न भवति। अहं पठन्नेव लिखामि इति यदि अहं वदामि, पठन्नेव अहं लिखामि, एवञ्च लेखनं पठनं सहैव भवति इति उक्तम्। अत्र मनोरञ्जनत्वं नास्ति। अतः मनोरञ्जनः भवेत्, तदेव चमत्कारकारी भवेत्, जनरञ्जनः भवेत्। राज्ञः
प्रतापम् असहमानाः शत्रवः यदा दिक्षु पलायिताः तदैव राज्ञः कीर्तिरपि तासु दिक्षु व्याप्ता इति सहृदय हृदय आह्लादकारी सहभावः अत्र उपवर्णितः where the association of two things where the association of two things is described in a delightful manner. Here, this is the important one. Sahokti, that means association. The association of two things is described in a delightful manner. The figure of speech is called Sahokti. Udaharanam. The fame of the king reached the end of the quarters along with his enemies. Okay? Along with his enemies. Yes. His fame, the fame of that king reached the end of the quarters. So, here the fame and the force of the king are said to have gone to the end of the quarters together. So this implies the delightful idea of the horse running with fear and at the same time spreading the fame of the king wherever they go. Yes, wherever they go, tatra rajnah kirtirapi tatraiva gata. Yatra shatravaha gataah तत्र राज्ञः कीर्तिरपि तत्र गता वर्तते इति अत्र समीचीनतया वर्णनं कृतम् अतः अत्र कः अलङ्कारः सहोक्तिरलङ्कारः सहोक्तेः अपरम् उदाहरणं छाया संश्रयते तलं विटपिनां शान्तेव पान्तैः समं मूलं ह्याति सरोजलस्य जलता ग्लानेव मलिनैः सह आचामति अहिमांशु दीधिति दीधितिरपः तप्तेव लोकैः समं निद्रा गर्भगृहं सा प्रविशति क्लान्तेव कान्ता जनैः समीचीनं वर्तते अत्र किं वर्ण्यते पवन इदानीं निद्रा आगच्छति तदेव अत्र उपवर्ण्यते Yes, it's too much words. It's difficult to अत्र understand. मध्याह्नकाले अतीव घर्मकालः किल इदानीम् अतः मध्याह्नकाले कथं भवति इति उच्यते मध्याह्नवर्णने इदानीं छाया पान्तैः सह तरुतलं संश्रयते मध्याह्नकाले वृक्षस्य छाया कुत्र भवति अधोभागे भवति अग्रभागे न भवति अत्रैव सूर्यः भवति मध्याह्नकाले अतः वृक्षस्य छाया कुत्र भवति अधोभागे भवति तत्रैव पन्तानः कुत्र भवन्ति तत्रैव भवन्ति मार्गे गच्छन्तः पुरुषाः आतपेन दग्धाः कुत्र गच्छन्ति वृक्षस्य छायामेव आश्रयन्ति एवञ्च छाया कुत्र वर्तते यत्र छाया वर्तते तत्रैव जनाः अपि तत्रैव आगमिष्यन्ति इयं सहोक्तिः इदानीम् इयं सहोक्तिः मध्याह्नकाले यत्र छाया भवति तत्रैव जनाः अपि आगच्छन्ति छाया तलं विटपिनां तलं शान्तेव पान्तैः समं पथिकाः भवन्ति पथिकैः साकम् इयं छाया अपि अत्यन्तं शान्ता इव मध्याह्नकाले अधोभागे एव छाया आगच्छति
वृक्षस्य अधोभागे जनाः आगमिष्यन्ति तद्वदेव इयं छायापि मध्याह्नकाले अत्यन्तं शान्ता इव तत्रैव आगच्छति समीचीनम् उक्तम् मूलं याति सरोजलस्य जडता ग्लानेव मीनैः सह एवं सरोजलस्य अनन्तरम् इदानीं जडता जडता नाम शैत्यं शीतलता मीनैः सह जल अधोभागं गच्छति अनन्तरं किं भवति इदानीं वापी मध्ये अथवा सरोवर मध्ये उपरि भागे शैत्यं न भवति घर्मकाले अन्तः गन्तव्यम् अधोभागे अन्तर्भागे पुनः शैत्यं गच्छति तत्रैव मीनाः अपि तत्रैव गच्छन्ति कुतः तत्र शैत्यं वर्तते अतः तदेव उच्यते इदानीं शैत्यं पुनः मीनैः सह जल अधोभागं गच्छति अनन्तरं सूर्यदीदितिः लोकैः सह जलं पिबति इदानीं घर्मकाले किं कुर्वन्ति जनाः तदा तदा एवं जलं पिबन्ति यदा भवति सर्वदा तद्वदेव जनाः घर्मकाले किं कुर्वन्ति जलं पिबन्ति कथमिव कैः साकं सूर्यस्य किरणैः साकं सूर्यकिरणाः किं कुर्वन्ति यत्र कुत्रापि यदि जलम् उपलभ्यते घर्मकाले पिबति तद्वदेव जनाः अपि घर्मकाले तदा तदा जलं पिबन्ति इति सहभावः प्रदर्शितः समीचीनं वर्तते आचामत्यहिमांशु दीदितिः तप्तेव लोकैः समम् निद्रा गर्भगृहं सह प्रविशति क्लान्तेव कान्ताजनैः अनन्तरं निद्रा वर्तते निद्रा कुत्र गच्छति निद्रा कान्तजनैः सह आभ्यन्तरगृहं गच्छति तदानीं घर्मकाले किं कुर्वन्ति स्त्रियः किं कुर्वन्ति बहिः नैव आगमिष्यन्ति घर्मकाले मीन्स् आतपकाल उष्णकालः इदानीं summer time in the summer in the summer time the ladies always कुत्र वसन्ति गृहे अधोभागे एव वसन्ति बहिः नैव आगमिष्यन्ति निद्रापि कुत्र गच्छति अन्तः एव गच्छति तदुच्यते निद्रा कान्तजनैः सह अभ्यन्तरं गृहं गच्छति इति जनरञ्जनसहभाववर्णनात् अत्र सहोक्तिः अलङ्कारः अनेन सार्धं विरहाम्बुराशैस्तीरेषु तालीदलमर्मरेषु इत्यादौ सहभावस्य अचमत्कारित्वात् नः सहोक्त्यलङ्कारः तद् मास्तु अस्माकं कुत्र सहोक्तिः वर्तते इति अस्माभिः उपवर्णिता छाया संश्रयते तलं विटपिनां शान्तेव पान्तैः समं मूलं ह्याति सरोजलस्य जडता ग्लानेव मीनैः सह आचामति अहिमांशु दीदितिः अहिमांशु दीदितिः इत्यस्य अर्थः कः हरये नमः सूर्यस्य किरणः हिमांशुश्चन्द्रमाश्चन्द्रः इन्दुः कुमुदबान्धवः हिमांशुः कः चन्द्रः चन्द्रः हिमांशुः अहिमांशुः सूर्यः हिमांशुः नाम चन्द्रः शीतकिरणः शीतकिरणः चन्द्रः
अहिमांशुः उष्णकिरणः सूर्यः। Hmm. अहि अहिमांशुदीदितिः। अहिमांशुदीदितिः नाम सूर्यस्य किरणः इत्यर्थः। ज्ञातं वा? Mhm. Idanim gnatam. तदेव लोकैः समं निद्रा गर्भगृहं सः प्रविशति क्लान्ते एव कान्तात्। भवती एकवारं पठतु। हा। Chaya छाया samshrayate talam. Cha. Ah. तलं विटपिनां Chaya samshrayate talam vitapinam. Shranteva pantaik samam. Moolam yati sarojalasya janata. Glaneva minaik saha. Achamatya himam shodhidhitira. Rapastapteva lokai samam. Nindra गर्भगृहं सह प्रविशति क्लान्तेव कान्ताञ्जनैः. समीचीनम्। ओके. ओके, तत्र किं वर्तते? दीदितिः अनन्तरं आचामत्यहिमांशु दीदितिः। दिद्धितिर् अपस्तप्तेव आहा, तप्तेव कः अर्थः? कः अर्थः? अहिमांशु दिद्धितिर् दीदितिः नाम सूर्यकिरणः। किरणः. अपः आम्. अपः अपः इत्यस्य अर्थं किम्? जलम्। आम्. जलम्. आप आपः इति नित्यबहुवचनान्तशब्दः। आपः Mm. आप Mhm. आपः आपः अपः अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु तावदेव। केवलं Mhm. बहुवचनं, केवलं बहुवचनमेव, एकवचनं द्विवचनं नास्ति। आपः Mm. आपः अपः। अपः इत्यस्य जलम् इति द्वितीयविभक्तिमध्ये जलं जले जलानि जलं जले जलानि इति वर्तते किल, तद्वत् जलानि इत्यर्थः अपः। Mm. द्वितीयविभक्ति बहुवचनम् इति वक्तव्यं, तावदेव। ज्ञातं वा? Aha. आपः इति प्रथमा विभक्ति एकवचनं, पुनः संबोधना मध्ये आपः इति भवति। द्वितीया विभक्ति बहुवचनं किं भवति? अपः। अपः. अपः इत्यस्य जलं Mhm. जलानि जलानि इति अर्थः। Mm. हम्म, हम्म। अतः मया किमुच्यते इदानीम्? अतः हरे नमः इति उच्यते। धन्यवादः आचार्य. हम्म। परश्वः मिलामः. अलेक्साण्डर् कुत्र वर्तते? अहं सैन्ट्-पीटर्बुर्ग् नगरे अस्मि। ओके ओके, अलेक्साण्डर्, गॉट इट? ऐ गाट् इट्। यस किञ्चित्। यस, ओके फाइन। हरे नमः। हरे नमः.